वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरं संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरं वन्दे संस्कृतमातरम्। एतावता तत्पुरुषसमासं बहुव्रीहिसमासं च वयं पठितवन्तः। तृतीयः समासः अस्ति द्वन्द्वसमासः इति पाठः। अत्र वयं द्वन्द्वसमासं रहस्यमिदमुच्यते इति 14 पाठात् पठामः। क्षम्यतां महोदय, न श्रूयताम्। हरि ओम्, श्रूयते वा? श्रूयते महोदय, श्रूयते। किञ्चित् उच्चैः वदामि वा? श्रीफणि महोदय, उच्चैः वदामि चेत् कथम्? यदि कापि समस्या स्यात् पुनः वदन्तु, किञ्चित् पश्यामः। उच्चैः वदन् अस्मि। एतेषु श्रूयते खलु? न, यस्य समस्या अस्ति सः वदतु। धन्यवादः सर्वेषाम्। एतेषु गीताश्लोकेषु स्थूलाक्षरैः मुद्रितानि पदानि परिशीलयत। 3 श्लोकाः सन्ति। यस्मान्नो द्विजते लोकः, लोकान्नो द्विजते च यः, हर्षामर्षभयोद्वेगैः मुक्तो यः स च मे प्रियः। मम प्रियः कः भवति इति भगवान् कृष्णः वदन् अस्ति। यस्मात् नः द्विजते लोकः, लोकान् न द्विजते च यः लोकं द्विजति इति धातोः, द्विजते इति धातोः कः अर्थः अस्ति? एकवारम्। उद्विजति महोदय। उद्विजति उद्विजति इति धातोः अर्थः कः श्लोकस्य? एकवारम्। उद्वेगं जनयन्ति प्रायः। अस्तु। यः लोकं प्रति उद्वेगादिकं न जनयति, कामक्रोधलोभादिकम् एमोशन्स् न वर्धयति, लोकद्वारा यः स्वयं न प्राप्नोति इति भावः श्लोकस्य। मुख्यः शब्दः अस्ति हर्ष आमर्ष भय उद्वेग। हर्ष मर्ष भय उद्वेगाः 4 गुणाः सन्ति। हर्षः नाम सन्तोषः, मर्षणं नाम दमनं, भयः नाम भीतिः, उद्वेगः नाम एमोशन् वा एङ्ग्सैटि इति शब्दाः सन्ति। एतेभ्यः 4 गुणेभ्यः मुक्तः यः भवति सः मम प्रियः अस्ति इति। नाम एते 4 गुणाः यस्मिन् न सन्ति, हर्षणं मर्षणं भयः उद्वेगः, एते 4 गुणाः यस्य भवन्ति, यस्य न भवन्ति सः मम प्रियः इति भक्तियोगे कृष्णः अर्जुनं वदति। अत्र शब्दः अस्ति हर्ष मर्ष भय उद्वेगाः इति 4 शब्दाः सन्ति। 4 शब्दानां समकाले कश्चन समासः जातः। अत्र एकं शब्दम् उक्तवान् अहं, समकाले। कारणं तत्पुरुषसमासः वा बहुव्रीहिसमासः वा अव्ययीभावसमासः वा कर्मधारयसमासः वा द्वयोः पदयोः प्रथमं समासः। तत्पदद्वयं मिलित्वा एकं पदं भवति। पुनः तृतीयपदेन सह समासः, 3 मिलित्वा एकपदं भवति। पुनः 4थपदेन सह मिलित्वा समासः। एवं क्रमेण पदद्वयस्य एव एकवारं समासः भवति अन्यसमासाः। किन्तु द्वन्द्वसमासः एकस्मिन्नेव समये बहूनां शब्दानां भवति। यथा रामः लक्ष्मणः, द्वौ रामलक्ष्मणौ, रामलक्ष्मणभरतशत्रुघ्नाः, रामलक्ष्मणभरतशत्रुघ्नाः, सीता रामलक्ष्मणाः। पश्यन्तु, एकवारमेव द्वन्द्वसमासः भवति।
च च इति योजयित्वा इतोपि सरलतया वक्तव्यं चेत् धृतराष्ट्रस्य ये 100 पुत्राः सन्ति कौरवाः सर्वेषामपि एकवारमेव वयं समासं कर्तुं शक्नुमः। तथा द्वन्द्वसमासस्य सामर्थ्यमस्ति, अन्येषां समासानां तथा सामर्थ्यं नास्ति। यथा भगवद्गीता श्लोकाः इति समासः अस्ति चेत् भगवतः गीता भगवद्गीता, भगवद्गीतायाः श्लोकाः भगवद्गीता श्लोकाः इति वक्तव्यं। नाम प्रथमं षष्ठीतत्पुरुषसमासः, पुनः द्वितीयषष्ठीतत्पुरुषसमासः। यद्यपि षष्ठीतत्पुरुषसमासद्वयमेव अस्ति, भगवतः गीता अथवा भगवता गीता इति वा कृत्वा भगवद्गीता इति साधनीयं प्रथमम् एकः समासः। ततः परं भगवद्गीतायाः एषः श्लोकः भगवद्गीताश्लोकः इति पुनः द्वितीयः समासः करणीयः भवति इति। अन्यसमासानां द्वन्द्वसमासस्य एकस्मिन् समये बहूनां पदानां समासं कर्तुं शक्नुमः। एतस्य एका उक्तिः अस्ति, चार्धे द्वन्द्वः, एण्ड्, आङ्ग्लभाषायाम् एण्ड् अस्ति AND, तस्मिन् अर्थे चकार अर्थे द्वन्द्वसमासः भवति। हर्षः च मर्षः च भयः च उद्वेगश्च, हर्षामर्षभयोद्वेगाः इति समासः भवति इति द्वन्द्वसमासस्य वैशिष्ट्यं। द्वितीयमेकम् उदाहरणं पश्यामः। समः शत्रौ च मित्रे च, यः मित्रे शत्रौ अपि समानदृष्टिं स्थापयति, तथा मान अपमाननयोः, मानं च अपमानश्च मानापमानौ अथवा नपुंसकलिङ्गे एव कुर्मः। मानं च अपमानं च मानापमाने नपुंसकलिङ्गे द्विवचने, తయోః మానాపమానయోః, మానము సమ్మానము అపమానముల యందు రెండు సందర్భాలలో కూడా ఆత్మ చింతన ఒకే విధంగా ఉంటుంది. వీడు అపమానం చేశాడు అని కోపం తెచ్చుకోవడం కానీ, సన్మానం చేసేసాడు అనేటువంటి దుష్టుల యందు కూడా ప్రీతి కానీ లేకుండా సమస్థితి సమానంగా వ్యవహరించే వ్యక్తి. నామ మాన అపమానయోః ద్వంద్వ సమాసः. శీత ఉష్ణ సుఖ దుఃఖేషు, शीतं च उष्णं च सुखं च दुःखं च शीतोष्णसुखदुःखानि, तेषु शीतोष्णसुखदुःखेषु, तेषु परिस्थितिषु అన్నమాట. చలిగా ఉన్నా ఎండగా ఉన్నా, సుఖాలున్నా కష్టాలున్నా, అన్ని పరిస్థితుల్లో కూడా సమస్థితిం యః ప్రాప్నోతి సహ మమ ప్రియः భవతి इति भगवद्गीतायां कृष्णः वदति. पश्यन्तु, हर्षामर्षभयोद्वेगाः इत्यत्र 4 पदानि, मानापमानयोः इति पदद्वयं, शीत उष्ण सुखदुःखेषु इत्यत्र 4 पदानि एकवारमेव अत्र समासे उपयुक्तानि सन्ति. एकमेव विग्रहवाक्यं भवति द्वन्द्वसमासस्य. पदानि कति वा भवन्तु, शीतं च उष्णं च सुखं च दुःखं च इति चकारं योजयित्वा बहूनां पदानां वयम् एकवारमेव द्वन्द्वसमासं कर्तुं शक्नुमः. इत्युक्ते द्वन्द्वसमासे पदसङ्ख्यां त्यक्त्वा एकमेव विग्रहवाक्यं भवति. किन्तु अन्यसमासेषु अस्माभिः किं करणीयम्, अत्र कः समासः अस्ति, द्वयोः पदयोः एकः समासः, तृतीयं पदं पुनः योजनीयं, चतुर्थं पदं पुनः योजनीयं, पञ्चमं पदं पुनः योजनीयं. यदा यदा पदं योज्यते तदा तदा विग्रहवाक्यं नूतनं, समासः अपि नूतनः भवति इति नियमः. तृतीयम् उदाहरणं पश्यन्तु. कटु आम्ल लवण अत्युष्ण तीक्ष्ण रुक्ष विदाहिनः, एते सर्वेपि गुणाः सन्ति. आहाराः राजसस्य इष्टाः, राजसगुणसम्पन्नः यः भवति, सत्त्वरजस्तमोगुणाः इति 3विध गुणाः सन्ति. यः सत्त्वगुणोत्पन्नः सः सात्विकः, रजोगुणसम्पन्नः राजसः, तमोगुणसम्पन्नः तामसः. राजसस्य रजोगुणयुक्तस्य उपरि उक्त
रुचियुक्तपदार्थाः प्रियाः भवन्ति. किं कटु, कारमु, आम्लमु, पुलुपु, लवणमु, उप्पु, अत्युष्णमु, अतिवेडि, एवम् एते गुणाः सन्ति. अत्र सर्वत्रापि द्वन्द्वसमासः अस्ति. कथं? कटु च, आम्लं च, लवणं च, अत्युष्णं च, तीक्ष्णं च, रुक्षं च, विदाहि च, एते सर्वे मिलित्वा कट्वाम्ललवणात्युष्णतीक्ष्णरूक्षविदाहिनः. विदाहिन् इति नकारान्तशब्दः अन्तिमः. अतः गुणी, गुणिनौ, गुणिनः इव अत्र रूपं स्वीकरणीयमस्ति. एवम् अत्र वयं त्रिषु श्लोकेषु द्वन्द्वसमासं दृष्टवन्तः. तस्य विग्रहवाक्यम् एकवारम् अधः पश्यामः. हर्षश्च, अमर्षश्च, भयं च, उद्वेगश्च, एते सर्वे के भवन्ति? हर्षामर्षभयोद्वेगाः प्रथमा विभक्तिः. तैः इति तृतीया विभक्तिं योजयामः चेत् हर्षामर्षभयोद्वेगैः इति विग्रहवाक्यम्. मानश्च, अपमानश्च, मानापमानौ, मानशब्दः अत्र पुंलिङ्गे स्वीकृतः अस्ति. मानं, सम्मानम् इति नपुंसकलिङ्गे अपि अस्ति, अत्र पुंलिङ्गे स्वीकृतं. मानश्च, अपमानश्च, मानापमानौ प्रथमा विभक्ति. षष्ठीद्विवचने तयोः मानापमानौ, मानापमानयोः इति विग्रहः. शीतं च, उष्णं च, सुखं च, दुःखं च, शीतोष्णसुखदुःखानि नपुंसकलिङ्ग बहुवचनं. तेषु परिस्थितिषु, तेषु शीतोष्णसुखदुःखेषु इति भवति. अनन्तरं कटुश्च, आम्लश्च, लवणश्च, अत्युष्णश्च, तीक्ष्णश्च, रूक्षश्च, विदाही च यः आहारः इत्यर्थः. तर्हि कट्वाम्ललवणात्युष्णतीक्ष्णरूक्षविदाहिनः इति रूपं भवति. तर्हि एवं द्वन्द्वसमासस्य अन्तिमपदम्, अत्र द्वन्द्वसमासे पश्यन्तु, अन्तिमं पदं यस्मिन् लिङ्गे भवति, सम्पूर्णसमस्तपदं तस्मिन् लिङ्गे भवति. अन्तिमं पदं यदन्तम्, अकारान्तं, इकारान्तं, उकारान्तं, नकारान्तम् अस्ति, तदन्तं भवति. शब्दरूपाणि तदनुसारं भवन्ति. यथा विदाही इति नकारान्तशब्दः, अतः सम्पूर्णशब्दः गुणी, गुणिनौ, गुणिनः इव भवति. कथम् इत्युक्ते कट्वाम्ललवणात्युष्णतीक्ष्णरूक्षविदाही, कट्वाम्ललवणात्युष्णतीक्ष्णरूक्षविदाहिनौ, कट्वाम्ललवणात्युष्णतीक्ष्णरूक्षविदाहिनः, गुणी, गुणिनौ, गुणिनः इति शब्दरूपाणि भवन्ति. सप्तविभक्तिषु अपि रूपं भवति. विदाहिनं, विदाहिनौ, विदाहिनः, विदाहिना, विदाहिभ्यां, विदाहिभिः, एवं रूपाणि. एतावत्पर्यन्तं द्वन्द्वसमासस्य सामान्यं परिचयं प्राप्तवन्तः. यत् पठितं तत्र कोऽपि सन्देहः स्यात् प्रष्टुं शक्नुवन्ति. महोदय नमस्कारः. महोदय अमर्षः इत्युक्ते का महोदय? एकवारं कोशं पश्यन्तु. अद्य द्रष्टुं न शक्तवान्, अथवा अहम् अग्रिमकक्षायां सूचयिष्यामि, परश्वः गुरुवासरे सूचयिष्यामि. तीक्ष्णः, रूक्षः घाट् इति वक्तुं शक्नुमः किञ्चित्. एतत् किञ्चित् पश्यन्तु एतेषां. तदेव महोदय, धन्यवादः. अन्यथा अग्रिमकक्षायाम् एतेषां सर्वेषामपि अर्थं वदामि. इदानीं समयः अल्पः अस्ति, एकैकं द्रष्टुं समयः गच्छति इति कृत्वा अन्यः कोऽपि वक्तुं शक्नोति चेत् वदन्तु, नो चेत् अग्रिमसप्ताहे चर्चां कुर्मः अर्धविषये. प्रक्रियाविषये कस्यापि ईर्ष्या निश्चयेन अमर्ष्य अन्ते ईर्ष्या. ओहो, एवं स्यात्. अन्यः कोऽपि प्रश्नः अस्ति? भवतु. अत्र शब्देषु यत्र सन्देहः अस्ति तत् भवन्तः पश्यन्तु, सन्देहादिकम्. इदानीम् एतां कथां सावधानं पठत. एका कथा अस्ति, कथां पठामः. कदाचित् कृष्णार्जुनौ अटनार्थं प्रस्थितौ.
तौ च आहारार्थम् अहोरात्रं ग्रामवननगरेषु अटितवन्तौ. अत्र अटनार्थं कृष्णार्जुनौ प्रस्थितौ. स्वगृहात् प्रस्थितवन्तः. कुत्रचित् देशभ्रमणं कुर्मः, देशाटनं कुर्मः इति. तौ किं कृतवन्तौ? अहोरात्रम्. अहः इत्युक्ते दिवाकालः, रात्रि इत्युक्ते रात्रिकालः. अहश्च रात्रिश्च अनयोः समाहारः अहोरात्रं. रात्रि पगलु लेकुंडा, रात्रि पगळ्ळु इत्यर्थः. ग्रामवननगरेषु अटितवन्तौ. अटन्तौ तौ स्वस्य सर्वं क्लेशं विस्मृत्य विविधानि शुभाशुभानि अनुभूतवन्तौ. विस्मयकराणि च दृश्यानि दृष्टवन्तौ. मार्गे केषाम् अनुभवः कीदृशः अस्ति इत्युक्ते शुभानि अपि दृष्टवन्तः, अशुभानि अपि दृष्टवन्तः. आश्चर्यकराणि बहूनि दृश्यानि तेषां पुरतः आसन्. नाम तेषां ग्रामे या स्थितिः न भवति ततः भिन्नम् अनुभवं यदा वयं प्राप्नुमः अस्माकम् आश्चर्यं भवति. यथा वयं चिन्तयामः कदाचित् वृद्धाः कार्यं न्यूनं कुर्वन्ति, किन्तु यदा वयं ग्रामेषु गच्छामः बहु परिश्रमशीलिनः भवन्ति. ते एकत्र न उपविशन्ति. नगरजनानां तु सः अनुभवः न भवति. ग्रामीणाः तु 80 वयस्काः अपि कृषिकार्यादिकं कुर्वन्ति. तदानीं अस्माकम् आश्चर्यं भवति. तादृश नूतन अनुभवान् ते प्राप्तवन्तः, शुभानि अपि अशुभानि अपि. कीदृशम् इति किञ्चित् अग्धः उदाहरणत्वेन वदति. सर्पनकुलस्य सङ्घर्षः. सर्पस्य नकुलस्य सङ्घर्षं दृष्टवन्तः. गजसिंहयोः युद्धं दृष्टवन्तः. खगमृगाणाम् आलापं दृष्टवन्तः. काकोलुकस्य च कलहं दृष्टवन्तः इत्यादिकं सर्वं तैः साश्चर्यं. नाम यद् वयं पुस्तके पठामः सर्पः नकुलः युद्धं कुरुतः इति वयं कदापि द्रष्टुं न शक्नुमः. किन्तु ते प्रत्यक्षरूपेण यदा पश्यन्ति అంటే పుస్తకాల్లో చదివి ప్రత్యక్షంగా చూసినప్పుడు మనకి తెలిసిన విషయమే అయినా కూడా మొదటిసారి చూసినప్పుడు ఆనందాన్ని ఆశ్చర్యాన్ని కలిగిస్తుంది. అత్ర సర్పః చ నకులశ్చ అనయోః సమాహారः సర్పనకులం. తస్య సర్పనకులస్య సర్పనకులము యొక్క యుద్ధము ఇత్యర్థే అత్రాపి ద్వంద్వసమాసः अस्ति. गजसिंहयोः युद्धं. खगमृगाणां, खगपक्षिणाम् अधः विद्यमानमृगाणां च आलापः, ध्वनिविशेषाः. काकः उलूकः. काकः అంటే కాకి, उलूकः इत्युक्ते गुड्लगूबा. अनयोः कलहः इत्यादिकं सर्वं तैः दृष्टमस्ति. एतेषु सर्वेषु सर्पनकुल, गजसिंह, खगमृग, काकोलुक एतेषु सर्वेषु अपि द्वन्द्वसमासः अस्ति. एकदा एकस्मिन् समये क्षुत् पिपासाभ्यां, क्षुत् इत्युक्ते बुभुक्षा, आकलि. क्षुत् पिपासाभ्याम् एताभ्यां द्वाभ्यामपि पीडितौ. एकवारमेव क्षुदपि अस्ति, पिपासा अपि अस्ति. ताभ्यां पीडितौ तौ कञ्चन ग्रामं प्राप्तवन्तौ. अत्र क्षुत् पिपासाभ्याम् इत्यत्रापि द्वन्द्वसमासः. समीपं किञ्चन गृहं गत्वा यदा जलं याचितं तदा गृहस्वामी तौ उच्चैः तर्जितवान्. ततः बहुषु गृहेषु तदेव अनुभूतं. तस्मिन् ग्रामे सर्वेपि तर्जनमेव कृतवन्तः. भवन्तां किमपि कार्यं नास्ति वा, सम्यक् कार्यं कुर्वन्तु, भिक्षाटनं कुर्वन्ति वा इति कलहं कृतवन्तः. ततः बहुषु गृहेषु तदेव अनुभूतं. कामक्रोधौ लोभमोहौ मदमात्सर्ये च दोषाः तान् जनान् परोपकारात् निवारयन्ति. कामः क्रोधः. अन्यं जनं दृष्ट्वा झटिति अस्माकं क्रोधः भवति. एवं वस्तु स्वीकरणे कामः, इच्छा भवति. वस्तुవుల మీద ప్రీతి లేదు, కొత్త వస్తువులు సంపాదించాలంటే కోరికలు. కామశబ్దస్య అత్ర కోరికలు. ధనం, ఐశ్వర్యం, సువర్ణం ఇత్యాది ప్రాప్తిः कामः अथवा क्रोधकारणेन. कामक्रोधौ दुर्गुणवेतौ. लोभमोहौ. लोभः इत्युक्ते पिसिनारितनं.
मोहः इत्युक्ते यत्किमपि वस्तु स्वयं स्वायत्तीकर्तुम् इच्छा వేరే మోహం అంటే లోభం అంటే పిసినారితనము, మోహం అంటే వేరే వారి వస్తువులు ఏదైనా వస్తువుని తన సొంతం చేసుకోవాలనేటువంటి కోరిక మోహం, దాని యందు అతి ప్రీతి. ఇది అపి గుణः లోభశ్చ మోహశ్చ లోభమోహం. మద మాత్సర్యం గర్వాది విషయः మదం చ మాత్సర్యం చ మదమాత్సర్యం ఏతే దోషాः తాన్ జనాన్ నివారయంతి. కిం अन्यः अपि जनः अस्ति तस्मै किञ्चित् जलदानेन पुण्यं भवति, जलं दातव्यं तस्य जीवनाय, तद् कर्तव्यमस्ति मनुष्यस्य. कीदृशं कर्तव्यम् इत्युक्ते परोपकारः इति गुणात् निवारयन्ति. नाम कामक्रोधकारणेन लोभमोहयोः कारणेन मदमात्सर्यकारणेन अन्यं जनं मनुष्यमिव न पश्यन्ति, तादृशी स्थितिः अस्ति तेषां. न कुत्रापि माधवार्जुनौ खाद्यं पेयं खाद्यपेयं प्राप्तवन्तौ. వీళ్ళిద్దరూ कुत्रापि भोजनं वा जलं वा न प्राप्तवन्तौ. माधव अर्जुनौ कृष्णार्जुनौ खाद्यं पेयं च अनयोः समाहारः खाद्यपेयं. तथापि धर्माधर्मवेत्ता धर्मश्च अधर्मश्च धर्माधर्मौ द्वन्द्वसमासः. पुनः वदनस्मि धर्मश्च अधर्मश्च धर्माधर्मौ द्वन्द्वसमासः. धर्माधर्मयोः वेत्ता తెలిసినవాడు, వేత్త ఇత్యుక్తే కర్త ధాత శ్రోత ఇవ వేత్త, జానాతి యః జానాతి సः వేత్త. ధర్మాధర్మయోः వేత్త ధర్మాధర్మముల యొక్క జ్ఞాని యः కృష్ణः अस्ति सः तान् ग्रामजनान् आशिषा अनुगृहीतवान्, आशीर्वादमेव दत्तवान्, न तु शापं वा कोपं वा न कृतवान् इति भगवतः गुणः सः. ततः अटन्तौ द्विवचनम् एव केशवार्जुनौ अन्यं ग्रामं प्राप्तवन्तौ. तत्र कस्मिंश्चित् गृहे जले याचिते सति क्षीरं भोज्यं च प्राप्तवन्तौ. पश्यन्तु, द्वितीयः ग्रामः उत्तमः तादृशः, जलं पृष्टवन्तौ तौ, किन्तु अतिथिसत्कारं कृत्वा क्षीरम् आहारं च दत्तवन्तौ, तत् प्राप्तवन्तौ एतौ. तस्मिन् ग्रामे अन्येषु इतरेषु 3-4 गृहेषु अपि तादृशमेव आतिथ्यं प्राप्तवन्तौ. तेषां कः गुणः आसीत्? लाभ अलाभौ, लाभमु नष्टमुలు, लाभालाभौ, रागद्वेषौ, ప్రీతి కోపాలు, నిందాస్తుతి, తిట్లు పొగడతారు, నిందాస్తుతి, ఏతే సర్వేపి తాన్ జనాన్ న బాధంతే. एवम् अनयोः भेदः यदि भवति, लाभः भवेत् चेत् कार्यं करोमि, लाभः न भवेत् कार्यं न करोमि इति बुद्धिः भवति अस्माकं. किन्तु लाभकारणेन वा अलाभकारणेन वा ते किमपि कार्यं न त्यक्तवन्तौ. अतिथिसत्कारः रागकारणेन अपि वयं कदाचित् कार्यं कुर्मः, द्वेषकारणेन कार्याणि त्यजामः. विरुद्धमपि भवति, रागकारणेन कतिचन कार्याणि वयं त्यजामः, द्वेषकारणेन कतिचन कार्याणि कुर्मः. कदा? यदि अस्माकं मनसि रागः वा द्वेषः वा भवति. यदि तन्नास्ति इदानीं कृष्णम् अर्जुनं च ते न जानन्ति, ग्रामे गच्छन्तः सन्ति, तेषां कृते प्रीतिकारणेन वा कोपकारणेन वा तैः अतिथिसत्कारः न दत्तः, तेषां कृते बाधा नासीत्. रागकारणेनापि द्वेषकारणेन वा सत्कारं कृतवन्तः इति बाधा नासीत्. స్వేచ్ఛయ అంటే లాభాలాభాలను పరిగణించకుండా రాగద్వేషాలను నిందాస్తుతులను ఏవి పట్టించుకోకుండానే వీళ్ళు వారికి సేవ చేశారు. అంటే ఈ గుణాలు కొన్నిసార్లు పనులు చేయడంలో మనల్ని ఇబ్బంది పెడతాయి, కొన్ని మనల్ని పని చేయడానికి ప్రోత్సహిస్తాయి. ఎటువంటి కారణము లేకుండా వాళ్ళు పరోపకారము అతిథి సత్కారం కృతవంతః ఇది గ్రామస్య గుణः. ధర్మమోక్షౌ యజ్ఞదాన తపాంసి ఏవ తేషాం లక్ష్యం ఆసీత్. తస్య గ్రామస్య జనానాం కిం లక్ష్యం ఆసీత్? లాభాలాభ రాగద్వేష నిందాస్తుతి, అంటే నన్ను పొగడాలి వీడు, నన్ను తిట్టకుండా ఉండాలి కాబట్టి దానం చేస్తున్నాను, ఇటువంటి భావనలు లేకుండా ధర్మ మోక్ష. ధర్మ ఇత్యుక్తే కర్తవ్యం, మోక్ష మోక్షప్రాప్తి, ఏతయో ద్వౌ తేషాం కార్యం.
यज्ञदानतपांसि धर्मं करणीयं मोक्षः प्राप्तव्यः तन्निमित्तं किं करणीयं यज्ञं दानं तपः एतानि कुर्वन्तः सन्ति तेषां लक्ष्यं यज्ञदानतपांसि यज्ञः च दानं च तपः च यज्ञदानतपांसि सकारान्त नपुंसकलिङ्गशब्दः भगवान् कृष्णः तान् उद्दिश्य अवदत् अस्मिन् ग्रामे दुर्भिक्षं भवतु नदीतटाकाः निर्जलाः भवन्तु वृक्षेषु लतासु च फलपुष्पाणि मा वर्धन्ताम् इति पश्यतु कृष्णः अतिथिसत्कारं प्राप्तवान् कष्टं च सुखं च प्राप्तवान् तेषां धार्मिकं जीवनं दृष्टवान् किन्तु सः उक्तवान् अस्मिन् ग्रामे दुर्भिक्षं भवतु नदीतटाकाः निर्जलाः नदीतटाकाः ये सन्ति नदी अनन्तरं सरोवराः ते सर्वेपि निर्जलाः जलरहिताः भवन्तु वृक्षेषु लतासु च फलपुष्पाणि न भवन्तु इति शापम् इव दत्तवान् अस्ति पूर्वग्रामे यत्र लाभादिकं न प्राप्तवान् तत्र आशीर्वादं दत्त्वा आगतवान् किन्तु अत्र शापम् इव दत्तवान् कष्टं दत्त्वा निर्गतवान् तत् श्रुत्वा विस्मितः अर्जुनः पृच्छत् भगवन् भवान् तु कृपासागरः सर्वेषां योगक्षेमं वहति योगं च क्षेमश्च योगक्षेमानयोः समाहारः एवं सति कथं दुष्टान् आशिषा अनुगृहीतवान् सज्जनान् च शप्तवान् श्रीकृष्णः वदत् पार्थ भवान् सृष्टिस्थितिलयस्य रहस्यं न जानाति सृष्टिः च स्थितिः च लयश्च सृष्टिस्थिति एतेषां समाहारः सृष्टिस्थितिलयाः लयम् इति नपुंसकलिङ्गे सृष्टिस्थितिलयस्य इति षष्ठी एकवचनं यदि विघ्नाः कष्टानि च भवन्ति तर्हि ग्रामे जनाः तत्र चिरं न तिष्ठन्ति ते आश्रयम् अन्विष्यन्तः अन्यत् स्थानम् उपगच्छन्ति नाम यत्र विघ्नाः कष्टानि इत्यादिकं भवति ते किं कुर्वन्ति तस्मिन् ग्रामे न तिष्ठन्ति अन्यत् ग्रामं गच्छन्ति अन्यत्र प्रविशन्ति ते आश्रयम् अन्विष्यन्तः अन्यत् स्थानं पश्यन्ति इदानीम् अस्मिन् ग्रामे कष्टमस्ति तर्हि किं कुर्मः बहुदिनानि न तिष्ठामः द्वितीयं ग्रामं गच्छामः यत्र सुखम् अस्ति सर्वविधसौविध्यानि सन्ति तत् स्थानं त्यक्तुं మనుష్యస్య స్వభావः నాస్తి ఎక్కడైతే ఆనందము సంతోషము సుఖాలు ఉన్నాయో ఆ స్థానాన్ని విడిచిపెట్టడానికి మనిషి ఒప్పుకోడు ఎక్కడైతే కష్టాలు ఎక్కువైపోయినాయో సమస్యలు ఎక్కువైపోయినాయో ఆ స్థానాన్ని విడిచిపెట్టి కొత్త స్థానానికి వెళ్ళిపోవాలని కోరుకుంటున్నారు తేన తేషు వర్తమానాः సద్గుణాः సర్వత్ర ప్రసృతాः భవంతి नाम एते सर्वेपि उत्तमाः सज्जनाः सन्ति यदि एतेषां कष्टं भवति किं भवति एते विभिन्नस्थानेषु गत्वा स्थिरं जीवनम् अन्यत्र गच्छन्ति तेन एतेषु विद्यमानगुणाः अन्यत्र गच्छन्ति यदि ते जनाः येषां कामक्रोधादिकम् अधिकमस्ति तेषां यदि सुखं नास्ति ते किं कुर्वन्ति तत् त्यक्त्वा अन्यत् स्थानं गच्छन्ति ते दुर्गुणाः अन्यत्र गच्छन्ति अतः ते दुर्गुणाः अन्यत्र न गच्छन्ति तस्मिन्नेव ग्रामे भवन्तु ते किन्तु एते उत्तमाः सज्जनाः एतेषां गुणाः लोकोपकारकाः सन्ति अतः एते सर्वत्र देशं प्रति गच्छन्ति यदि अत्रैव सम्यक् जीवनमस्ति एते कुत्रापि न गच्छन्ति तर्हि गुणाः अत्रैव सीमिताः सन्ति అంటే మంచి గుణాలన్నీ ఈ ఊళ్ళోనే ఉండిపోతాయి చెడ్డ గుణాలన్నీ ఆ ఊళ్ళోనే ఉండిపోవాలి ఈ గుణాలు దేశం మొత్తం వ్యాపించాలి अतः किमुक्तवान् एते कष्टम् अनुभवन्ति यदा कष्टं भवति एते एतत् ग्रामं त्यक्त्वा द्वितीयं ग्रामं गच्छति एकः परिवारः अपरः परिवारः अन्यत् ग्रामं गच्छति तेन तस्मिन् ग्रामे एते सद्गुणाः अपि व्याप्ताः भवन्ति इति तेन तेषु वर्तमानाः सद्गुणाः सर्वत्र प्रसृताः भवन्ति ग्रामे यदि सर्वविधं सौविध्यं भवति तर्हि जनाः सुखभोगेषु रममाणाः बहिः नैव आगच्छन्ति येन तेषां सद्गुणाः तत्रैव भवन्ति उत्तमानां गुणानां प्रसारः यदि सर्वत्र इष्यते तर्हि उत्तमजनानां सर्वत्र गमनम् आवश्यकम् अपेक्षणीयं तस्मात् अहं सज्जनानाम् अशुभम् आकाङ्क्षितवान् इति
एतत् रहस्यं श्रुत्वा कृष्णस्य स्वस्य च अन्तरं नाम कृष्णस्य चिन्तनस्य अर्जुनस्य चिन्तनस्य च भेदं ज्ञात्वा नाम सुखं ये दत्तवन्तः तेषाम् अस्तु सुखं भवतु इति उक्तवन्तः, ये दुःखं दत्तवन्तः भवन्तः छिचि इति उक्त्वा आगच्छामः, ते तान् गुणान् अन्यत्र प्रसारयन्ति। तर्हि कृष्णस्य भगवतः चिन्तनस्य मानवचिन्तनस्य च मध्ये भेदः सः भवति इति आश्चर्यम् अनुभूतवान् अस्ति। वयं कदाचित् कष्टं सुखम् इति चिन्तयामः, किन्तु देवः किञ्चित् विशिष्टं चिन्तनं कुर्वन् भवति इति अस्माभिः अवगन्तव्यम्। अत्र कथायां कोऽपि सन्देहः स्यात् प्रष्टुं शक्नुमः। हरि ओम्। सम्यक् अवगम्यते महोदय, धन्यवादः। यदि प्रश्नः नास्ति अग्रे गच्छामि। एकवाक्येन उत्तरयत। कौ अटनार्थं प्रस्थितौ? कृष्णार्जुनौ अटनार्थं प्रस्थितौ। सम्यक्, कृष्णार्जुनौ। धर्माधर्मवेत्ता कः? श्रीकृष्णः। कृष्णार्जुनौ। द्वितीयस्य कृष्णः एव, प्रथमस्य कृष्णार्जुनौ। तृतीयः प्रश्नः, भगवान् कृष्णः ग्रामजनान् उद्दिश्य किम् अवदत्? आशिष अनुगृहीतवान् प्रथमग्रामस्य, द्वितीयग्रामस्य भिन्नम् उक्तवान्। विस्मितः अर्जुनः किम् अपृच्छत्? भगवान् कृपासागरः। कृष्णसागरः कृपासागरः अस्ति, किमर्थम् एतेषां कृते भवान् कष्टं दत्तवान् इति पृष्टवान् अस्ति। अस्तु, के सुखभोगेषु रममाणाः बहिः नैव गच्छन्ति? जनाः बहिः न गच्छन्ति। जनाः रिक्तस्थानं ततः अटन्तावेव केशवार्जुनौ अन्यं ग्रामं प्राप्तवन्तौ। वृक्षेषु लतासु च फलपुष्पाणि मा वर्धन्तां। पार्थ भवान् सृष्टिस्थितिलयस्य रहस्यं न जानाति। तस्मात् अहं सज्जनानां आकाङ्क्षिताः। एतानि सर्वाणि कथाधारण वाक्यानि सन्ति। इतः परं वयं द्वन्द्वसमासस्य पठनं कुर्मः। कथायां स्थूलाक्षरैः मुद्रितानि एतानि समस्तपदानि सावधानं पठत। अत्र द्वन्द्वसमासे एव कश्चन भेदः अस्ति। प्रथमं पठामि अहं पदानि, भेदः कः अस्ति इति भवद्भिः वक्तव्यं। कृष्णार्जुनौ, शुभाशुभानि, खगमृगाणां, लोभमोहौ, योगक्षेमम्, अहोरात्रः, सर्पनकुलस्य, क्षुत्पिपासाभ्यां, धर्ममोक्षौ, सृष्टिस्थितिलयस्य, ग्रामवननगरेषु, गजसिंहयोः, कामक्रोधौ, यज्ञदानतपांसि। एतानि पदानि सन्ति। एतेषां विग्रहवाक्यमहं सामान्यतया उक्तवान् एव अस्मि। इदानीम् अत्र सर्वत्र समानता अस्ति वा भेदः अस्ति? भेदः अस्ति महोदय। अस्ति भेदः। कः भेदः? खगमृगाणाम् इत्यत्र नपुंसकलिङ्गे एकवचने एव समस्तपदमस्ति। मृगाणाम् इत्यत्र मृगाणां षष्ठी खगाः बहवः, मृगाः बहवः, खगमृगाः बहवः, तेषां खगमृगाणां तत्र समस्या एव नास्ति, अन्यत्र अस्ति समस्या। योगक्षेमं महोदय। योगक्षेमं, योगः क्षेमः द्विवचने भवेत्, किन्तु योगक्षेमम् इति अस्ति। अहोरात्रः तत्रापि द्विवचनं भवेत्, एकवचनमस्ति। सर्पनकुलं तत्रापि एकवचनमस्ति। अनन्तरं सृष्टिस्थितिलयस्य बहुवचनं भवेत्, एकवचनमस्ति। अन्यत्र सर्वत्र द्विवचनं वा बहुवचनं, द्वौ चेत् द्विवचनं, बहवः चेत् बहुवचनमस्ति। यथा खगमृगाणाम् इत्यत्र
खगः मृगः चेत् खगमृगौ द्विवचने एव, किन्तु वने एकः खगः एकः मृगः न भवति, बहवः खगाः बहवः मृगाः, अतः खगमृगाणां नाम समासविग्रहवाक्ये एव बहुवचनं स्वीकरणीयं। कृष्णः एकवचनम्, अर्जुनः एकवचनं, कृष्ण अर्जुनौ, किन्तु खगमृगाणां चत्र खगाः मृगाः च खगमृगाः इति विग्रहवाक्यं स्वीकरणीयं। यथा बालकाः बालिकाः बालकबालिकाः इति वयं वदामः, तत्र पूर्वमेव बहुवचनम् अस्ति इति स्वीकरणीयं, विग्रहवाक्ये अपि बहुवचनं। किन्तु कृष्णार्जुनौ इत्यत्र द्वयमेव अस्ति, गजसिंहौ गजः सिंहः द्विवचनमेव अस्ति, कामक्रोधौ द्विवचनमस्ति इति कारणेन विग्रहवाक्ये एकवचनमेव स्वीकरणीयं। कामः क्रोधः, गजः सिंहः, कृष्णः अर्जुनः, शुभम् अशुभम् इति विग्रहवाक्यं करणीयं। शुभाशुभानि इत्यत्र बहुवचनमस्ति पश्यन्तु, अतः विग्रहवाक्यं कथं भवेत्? शुभाः अशुभाः च अनयोः समाहारः। नपुंसकलिङ्गे दत्तमस्ति, अतः नपुंसकलिङ्गे स्वीकरोतु। शुभानि च शुभानि अशुभानि च, शुभानि च अशुभानि च शुभाशुभानि इति विग्रहवाक्यस्तरे एव बहुवचनं स्वीकरणीयम् इति व्यवस्था। तर्हि किञ्चित् बिन्दुशः पठामः। द्वौ बालकौ कृष्णः अर्जुनः, तर्हि विग्रहवाक्यं कथं भवति? कृष्णः च अर्जुनः च। एका बालिका एकः बालकः, सीता च रामश्च, सीता रामौ कृष्णार्जुनौ लवकुशौ इति विग्रहवाक्यम्। अत्र नियमः कः इत्युक्ते अन्तिमपदं यस्मिन् लिङ्गे भवति तदनुसारं यदि पदद्वयं द्विवचनं, त्रीणि चत्वारि पदानि सन्ति अथवा बहुवचनमस्ति बहुवचने च करणीयं। यथा सीतारामौ रामलक्ष्मणौ सीतारामलक्ष्मणाः इति करणीयम्। अग्रे ग्रामवननगरेषु इति पदमस्ति, पश्यन्तु, तृतीयपङ्क्तौ प्रथमं ग्रामः अथवा बहुवचने स्वीकरोतु, ग्रामाः वनानि च नगराणि च ग्रामवननगरेषु इत्यपि शक्यते। ग्रामः वनं नगरम् इति अपि शक्यते, दोषः नास्ति, किन्तु ते गच्छन्तः बहून् ग्रामान् बहूनि वनानि बहूनि नगराणि दृष्ट्वा गतवन्तः इति कारणेन बहुवचनमपि कुर्मः चेत् समस्या नास्ति। तर्हि विग्रहवाक्यं कथं? ग्रामाः च वनानि च नगराणि च। तर्हि नगरमिति नपुंसकलिङ्गे अस्ति, ग्रामशब्दः यद्यपि पुंलिङ्गे अस्ति, नगरं नपुंसकलिङ्गे इति कारणेन तस्य सम्पूर्णपदस्य नपुंसकलिङ्गे प्रयोगः ग्रामवननगराणि इति प्रयोगः करणीयः। एवं व्यवस्था अस्ति। अग्रे किञ्चित् पठामः। कृष्णश्च अर्जुनश्च कृष्णार्जुनौ, अहश्च रात्रिश्च अहोरात्रः, ग्रामश्च वनं च नगरं च ग्रामवननगराणि। अत्र एकवचने अस्ति, चिन्ता नास्ति, किन्तु ग्रामशब्दः पुंलिङ्गे नगरं नपुंसकलिङ्गे अस्ति इति कारणेन सम्पूर्णपदस्य नपुंसकलिङ्गे प्रयोगः। शुभानि च अशुभानि च शुभाशुभानि, सर्पश्च नकुलश्च अनयोः समाहारः सर्पनकुलम् इति समाहारद्वन्द्वः इति एतस्य समासस्य नाम। इतरेतरद्वन्द्वः समाहारद्वन्द्वः इति द्विधा भवति। इतरेतरद्वन्द्वे द्विवचनं बहुवचनमिति नियमः। समाहारद्वन्द्वे सर्वदा नपुंसकलिङ्गे एव भवति प्रयोगः इति। गजश्च सिंहश्च गजसिंहौ, खगाश्च मृगाश्च खगमृगाः, क्षुत् च पिपासा च क्षुत्पिपासे, कामश्च क्रोधश्च कामक्रोधौ, लोभश्च मोहश्च लोभमोहौ, धर्मश्च मोक्षश्च धर्ममोक्षौ, यज्ञश्च दानं च तपश्च यज्ञदानतपांसि, योगश्च क्षेमं च अनयोः समाहारः योगक्षेमम् इति समाहारद्वन्द्वः। अतः एकवचने तत्र प्रयोगः। योगक्षेमालु
ఇది ఒకటే పదంగా తీసుకోవాలి సమాసంలో. మిగిలిన చోట రామలక్ష్మణులు ద్వివచనం ఉంటుంది. యోగక్షేమాలు అనేటువంటిది ఏకవచనంలో తీసుకోవాలి సంస్కృత దృష్ట్యా. సృష్టిశ్చ స్థితిశ్చ లయశ్చ ఏతేషాం సమాహారः సృష్టి స్థితి లయం తస్య సృష్టి స్థితి లయస్య ఇది విగ్రహవాక్యం. ఇదాनीं ఏతాని వాక్యాన్ని సావధానం పఠత. యుధిష్ఠిరార్జునౌ పాండవేషు అన్యతమౌ స్తః. పాండవులలో వీరు కూడా ఒకరిద్దరు. ఎవరిద్దరు? యుధిష్ఠిరార్జునౌ. యుధిష్ఠిరశ్చ అర్జునశ్చ యుధిష్ఠిరార్జునౌ ఇది వాక్యం. రాగద్వేషౌ మానవం కలుషితం కురుతః. వ్యాస కణ్వ కపిలాః ఋషయః మంత్రవేత్తారః మునయః. వ్యాసః చ కణ్వః చ కపిలశ్చ వ్యాస కణ్వ కపిలాః మంత్రవేత్తారः మునయः సంతి. हेमंत शिशिर वसंताः ऋतवः सन्ति. हेमन्तः च शिशिरः च वसन्तः च हेमंत शिशिर वसन्ताः प्रमुखाः ऋतवः वर्तन्ते. भरणी कृत्तिका रोहिण्यः सप्तविंशत्यां नक्षत्रेषु अन्तर्भवन्ति. बहुवचनमेव अस्ति. व्याकरणनिरुक्तं पश्यन्तु. व्याकरणं च निरुक्तं च अनयोः समाहारः व्याकरणनिरुक्तं वेदाङ्गेषु अन्तर्भवति. पश्यन्तु अत्र अन्तर्भवति इति एकवचने अस्ति. कारणं समाहारद्वन्द्वं मिलित्वा एकवचनान्तं भवति, अतः अन्तर्भवति इति करणे. कुरुक्षेत्रे रथिकाश्वारोहं युद्धम् अकरोत्. रथिक अश्व आरोहं युद्धम् अकरोत् इति यत्र विग्रहवाक्यमस्ति. अत्र पश्यन्तु. रथिकाश्च अश्वारोहाश्च अनयोः समाहारः रथिकाश्वारोहम् इति द्वन्द्वसमासः. समाहारद्वन्द्वः. समाहारद्वन्द्वम् उक्तवान् खलु, सर्वदा एकवचने भवति. उदरहृदयम्. उदरं च हृदयं च अनयोः समाहारः उदरहृदयं. मनुष्यस्य सर्वेषां प्राणिनः प्रमुखम् अङ्गं भवति. एतेषु सर्वेषु अपि समस्या नूतनत्वं कुत्र अस्ति? व्याकरणं च निरुक्तं च अनयोः समाहारः व्याकरणनिरुक्तं. रथिकाश्च अश्वारोहाश्च अनयोः समाहारः रथिकाश्वारोहम् इति एकवचने अस्ति. इदानीम् अस्माकं सन्देहः भवति, कुत्र इतरेतरद्वन्द्वः करणीयः, कुत्र समाहारद्वन्द्वः करणीयः इति प्रश्नः भवति. तस्मिन् विषये वयम् इदानीं पठामः. इदानीं पूर्वं वयं यानि उदाहरणानि पठितवन्तः सर्वाणि द्वन्द्वसमासस्येव उदाहरणानि. द्वन्द्वसमासः उभयपदार्थप्रधान. समासे विद्यमानद्वयोः అనడం కన్నా ఉన్న అన్ని పదాలు అంటే బహువచనంలోనే 4 పదాలు అంటే 4 పదాలకి సమానమైన ప్రాధాన్యం ఉంటుంది. సీతారామలక్ష్మణాః గచ్చంతి. రామः గచ్చతి వా లక్ష్మణः గచ్చతి అథవా సీతా గచ్చతి? सर्वे अपि गच्छन्ति. त्रयः अपि गच्छन्ति. क्रियापदं योजयामः तर्हि तत्र अवगच्छामः. सर्वेपि गच्छन्ति इति उभयपदार्थं. समासंలో ఉన్న అన్ని పదాలకి కూడా అర్థం ప్రధానం. तत्र द्वयोः पदयोः बहूनां पदानां वा युगपत् समासः भवति. द्वन्द्वसमासभेदाः. इतरेतरद्वन्द्वः. इतरेतरयोगे वर्तमानं सुबन्तं समस्यते. इतरेतरयोगः नाम मिलितानाम् एकस्मिन् अर्थे अन्वयः इतरेतरयोगः. వేర్వేరు పదాలలో వేర్వేరు వాటిల్లో ఉన్నటువంటివి ఒక సమూహం సామాన్య గ్రూప్ తెలియచేసేటువంటి అర్థంలో ఇతరేతర యోగः వాక్యే పృథక్ పృథక్ అన్వయः భవతి. ఇత్యుక్తే రామలక్ష్మణौ గచ్చతः ఇత్యుక్తే రామः గచ్చతి లక్ష్మణः अपि गच्छति इति पृथक् पृथक् अन्वयः. अहिनकुलं युध्यति इति भवति. इत्युक्ते द्वौ मिलित्वा युद्धं कुरुतः इति. ఆ రెండు కలిసి ఒకటి పరస్పరంగా యుద్ధం చేస్తున్నాయి. ఇట్లా
సమాహార ద్వంద్వాన్ని తీసుకోవాలి. యుధ్యతి ఏకవచనంలో ఉంటుంది కదా. కహ యుధ్యతి ఇత్యుక్తే సర్పోపి నుధ్యతి నకులః అపి నుధ్యతి. ఆ రెండు కలిపి యుద్ధం చేసుకుంటున్నాయి అనే అర్థంలో కలిపి అర్థం చెప్పాలి. ఇక్కడ ఇతర యోగం అన్నప్పుడు క్రియాపదంలో వేరువేరుగా ఒక్కొక్కటి క్రియాపదంలో అన్వయం పొందుతుంది. యథా హరిహరౌ ప్రణమామి, అహం హరిమపి ప్రణామి హరం అపి ప్రణమామి ఇది ఇతరేతర ద్వంద్వస్య అర్థబోధ. హరిహరౌ హరిశ్చ హరశ్చ హరిహర గురవః హరిహర గురవః హరిః చ హరః చ గురుః చ హరిహర గురవః. మాతా చ పితా చ మాతా పితరౌ రామః చ లక్ష్మణः చ భరతः చ శత్రుఘ్నः చ రామలక్ష్మణ భరత శత్రుఘ్నా. రామలక్ష్మణ భరత శత్రుఘ్నాः దశరథस्य పుత్రः. రామः अपि दशरथस्य पुत्रः, लक्ष्मणोऽपि दशरथस्य पुत्रः. एवं पृथक् पृथक् अन्वयः भवति. समाहारद्वन्द्वे समूहरूपेण भवति. यथा इतरेतरद्वन्द्वसमासस्य नियमं पश्यन्तु. समस्तपदे यदि द्वे पदे भवतः तर्हि समस्तपदं द्विवचनान्तं. बहूनि पदानि भवन्ति तर्हि बहुवचनान्तं च भवति. समाहारद्वन्द्वः किञ्चित् भिन्नः. इदानीं समाहारद्वन्द्वं पठामः. समाहारो नाम समूहः. यत्र द्वयोः बहूनां वा समूहरूपेण भानं तत्र समाहारद्वन्द्वः. पाणी च पादौ च एतेषां समाहारः पाणिपादं. కాళ్ళు చేతులు కడుక్కుంటున్నాను అన్నప్పుడు పాణిపాదం అనేటువంటి పదం మొత్తము నాలుగింటిని కలిపి ఒక గ్రూప్గా చూపిస్తుంది. అన్వయం క్రియాపదంలో అన్వయం కూడా ఒకటే. పాణిపాదం కాళ్ళు చేతులు అన్నీ కలిపి కడుగుతున్నాం అంటే కాళ్ళు రెండు ఒకసారి చేతులు రెండు ఒకసారి. ఏవం సమూహం బోధయతి పాణిపాదం. ఘటశ్చ పటశ్చ ఎతయోః సమాహార ఘటపటం. సమాహారద్వంద్వే సమూహార్థం బోధయతి. అన్వయः अपि క్రియాపదే అన్వయः अपि సమూహరూపేణ భవతి. అంటే దాని పక్కన వచ్చే క్రియాపదము ఏకవచనంలో ఉంటుంది. సో ఆ మొత్తం కలిపి క్రియాపదంలో అన్వయం చేసుకోవాలి. పాణిపాదం ప్రక్షాళయామి ఏకవచనే భవతి తద్. ఘటపటం ఆనయతి, ఘటమపి ఆనయతి పటమపి ఆనయతి. किन्तु समानान्तरं घटपटम् अस्ति इति वक्तव्यं. घटं पृथक् पटं पृथक् अतः स्तः इति प्रयोगः न, अपि तु घटपटम् अस्ति. सूत्रेषु संज्ञापरिभाषम् अस्ति इति वाक्यं भवति. एतेषु केषाञ्चन प्रदानां समाहारद्वन्द्वः एव भवति, अन्यत्र इतरेतरद्वन्द्वः भवति इति भावः. इदानीम् अहिनकुलं युध्यति इति वाक्यं वक्तव्यम्. अहिनकुलम् अहिश्च नकुलश्च अहिनकुलं क्रियापदम् एकवचने भवति इति समाहारद्वन्द्वस्य नियमः. समाहारद्वन्द्वस्य पुनः नियमं वदामि. किं समाहारद्वन्द्वे समस्तं पदम् एकवचने भवति, अतः क्रियापदमपि एकवचने भवति, तस्य प्रयोगः अपि एकवचने करणीयः इति नियमः. अस्तु. प्राण्यङ्गानां तूर्याङ्गानां सेनाङ्गानां च समाहारद्वन्द्वः भवति. प्रथमः नियमः. ఎక్కడెక్కడ సమాహారద్వంద్వ విషయ ప్రశ్నः अस्ति वा कस्यापि प्रथमम् अनन्तरं नियमं पठामः. महोदय, प्रसादमहोदय वदतु. अहोरात्रः इति रूपं कथं सिद्धम्? तत्र प्रक्रियायाम् अहश्च अहन् इति नकारान्तशब्दः महोदय. रात्रिः इति इकारान्तः स्त्रीलिङ्गशब्दः. नकारस्य पुनः सन्धिकारणेन अहस् इति नकारस्य स्थाने सकारादेशः भवति. प्रथमं सा नकारस्य स्थाने सकारः, सकारस्य पुनः श्चुत्वसन्धौ शकारः इति क्रमः अस्ति. अहश्च इत्यत्र वदामि. अहोरात्रम् इत्यत्र किं वदामि? अहन् इति नकारः प्रथमं सकाररूपेण भवति. सकारस्य वयं किं कृतवन्तः? पूर्वरूपसन्धौ रामोऽत्र रामोऽपि इत्यादिषु सकारस्य किं कृतवन्तः? उकारं कृतवन्तः. स्मरति खलु? मम सन्देहः सः न महोदय, अहश्च रात्रश्च
इतरेतरद्वन्द्वे अस्ति रात्रिः स्त्रीलिङ्गे अतः अहोरात्री भवेत् अतः अहोरात्रः पुल्लिङ्गे कथम् इति मम सन्देहः। वदामि वदामि एकवारम् अहं क्रमशः वदन्नस्मि। प्रथमम् अहः शब्दः अनन्तरं रात्रिशब्दस्यापि विषये वदामि। इदानीम् अहन् इति शब्दस्य नकारस्य सकारः सकारस्य उकारः अहो इति रूपं जातं। रात्रिः इति पदे इकारान्तस्त्रीलिङ्गस्य समाहारद्वन्द्वे समासान्ते टच् इति कश्चन प्रत्ययः आगच्छति। आवश्यकं चेत् लिखतु किं वदामः समासान्तः प्रत्ययः टच् इति कश्चन प्रत्ययः। टच् मध्ये टकारः चकारः च गच्छति अकारः तिष्ठति अ अवशेषः भवति। रात्रि अ इकारस्य लोपः भवति रात्र इति शब्दः भवति। अहोरात्रम् अहोरात्रः इति प्रयोगः तत्र भवति। धन्यवादः। अत्र समासान्तप्रत्ययः टच् इति कश्चन प्रत्ययः अस्ति। भवान् यदि समासपुस्तके एतत् पठितुं शक्नोति चेत् तत्र विवरणम् इतोपि विस्तृतरूपेण कुत्र कुत्र भवति इति लिखितं। सम्यक्। मम प्रश्नः अपि तावदेव महोदय। మహోదయ वदतु। సమాహార ద్వంద్వంలో వీడు విగ్రహవాక్యం చేసినప్పుడు అంటే ఏకవచనం చేయాలా బహువచనం చేయాలా అని ఎలా తెలుస్తుంది మహోదయ? प्रथमं भवतः प्रश्नः सम्यक् अस्ति। समाहारद्वन्द्वविषये नियमान् किञ्चित् प्रथमं वदामि पश्यन्तु। समाहारद्वन्द्वे समासपूर्वं तत्र एकवचनं चेत् एकवचनं द्विवचनं चेत् द्विवचनं बहुवचनं चेत् बहुवचनं विग्रहवाक्ये लेखनीयं। यथा पाणिः एकवचनं पाणी द्विवचनं रेण्डु चेतुलु। पादः एकवचनं पादौ द्विवचनं पादौ। विग्रहवाक्ये यथा तथं भवति। पाणी च पादौ च अहश्च रात्रिश्च अहिश्च नकुलश्च सर्पनकुलौ सर्पश्च नकुलश्च सर्वम् एकवचने एव भवति। एकवचनं चेत् एकवचनं द्विवचनं चेत् द्विवचनं बहुवचनं चेत् बहुवचनं कुत्र विग्रहवाक्ये। किन्तु समाहारकरणानन्तरं पाणी च पादौ च द्विवचनमेव एतेषां समूहः समाहारः किं भवति? विग्रहवाक्यानन्तरं समासः यदा भवति तदा एकवचने तस्य करणीयं पाणिपादम् इति भवति। समास अनन्तरं समासपूर्वं यथा तथं द्विवचनं चेत् द्विवचनं एकवचनं चेत् एकवचनं बहुवचनं चेत् बहुवचनं। विग्रहवाक्ये परिवर्तनं नास्ति। समास अनन्तरमेव तादृशी शक्तिः भवति। पाणिपादं घटः च पटः च एतयोः समाहारः घटपटं। संज्ञा च परिभाषा च एकवचने अस्ति स्त्रीलिङ्गे अस्ति किन्तु संज्ञा परिभाषम् इति समाहारद्वन्द्वः भवति इति प्रथमम्। इदानीं प्रश्नः भवति कुत्र समाहारः कुत्र इतरेतरः इत्यस्य उत्तराणि अग्रे पठामः। इदानीं भवती अवगतवती वा प्रश्न उत्तरं मम? अस्तु महोदय। విగ్రహవాక్యంలో ఆ శబ్దము ఏ లింగంలో ఏ వచనంలో ఉంటే ఆ వచనంలోనే ఆ లింగంలోనే ప్రయోగం చేయాలి విగ్రహవాక్యంలో. పాణి పాణి పాణయః ఇకారాంత పుంలింగ శబ్దం. హరి హరి హరయః ద్వివచనం రెండు చేతులు కాబట్టి పాణి. పాదం పుంలింగం పాదః పాదౌ పాదాః ద్వివచనం రెండు కాళ్ళు కాబట్టి పాదౌ. ఘటః పుంలింగ ఏకవచనం ఘటః చ పటః చ. సంజ్ఞా ఆకారాంత స్త్రీలింగ ఏకవచనం సంజ్ఞా చ పరిభాషా చ. విగ్రహవాక్యంలో ఏ విధంగా శబ్దరూపం ఉందో ఆ విధంగానే చెయ్యాలి. సమాసము తరువాత అది ఏకవచనంలోకి వెళ్తుంది. మహోదయ ఇప్పుడు ఘటపటం అన్న దాంట్లో ఘటశ్చ పటశ్చ ఏతయోః సమాహారः అని అన్నా కరెక్టే, ఘటాశ్చ పటాశ్చ అన్నా కూడా కరెక్టేనా? శక్యతే, దోషः నాస్తి. బహవः ఘటాः సంతి బహవः పటాः సంతి తదాनीं दोषः नास्ति. महोदय अहोरात्रम् इति समाहारद्वन्द्वः. इदानीम् तस्य पूर्वप्रश्नः कः आसीत् भवती श्रुतवती वा महोदय? ఇంతకు ముందర ఒక ఆవిడ ప్రశ్న అడిగారు కదా, విన్నారా మీరు? అది విన్నారా అది లేదా మీరు?
విన్నానండి. ఏం అడిగారు ఆ ప్రశ్న ఆవిడ? ఘటశ్చ పటశ్చ ప్రశ్న ఏమిటి? సమాహార ద్వంద్వమా ఇదా అని. అని కాదు. ఘటశ్చ ఏకవచనం, పటశ్చ ఏకవచనం ఉంది, ఘటపటమైంది. ఘటాశ్చ అవును. పటాశ్చ బహువచనంలో ఘటాశ్చ. ఉన్నప్పుడు కూడా ఘటపటం అవుతుందా అని అడిగారు. అంటే అవును. తప్పుగా అనుకోవద్దు, ఎదుటి వాళ్ళు అడిగే ప్రశ్న కూడా మనం వినాలి. ఎందుకంటే ఆ ప్రశ్న కూడా మనకి రావచ్చు రేపో ఎల్లుండో. అస్తు ఇదాनीं वदतु भवत्याः प्रश्नः कः? अहोरात्रम् इत्यत्र किमो पृष्टवती, वदतु आं महोदय. वदतु प्रश्नः कः भवत्याः? అహోరాత్రం ఇది సమాహార ద్వంద్వం అవుతుందా అది. आम् भवति भवति अहोरात्रम् इति समाहारद्वन्द्वः एव. कृपया अन्यः यदा प्रश्नं करोति तद् सावधानतया शृणुमः, यतः श्वः स एव प्रश्नः अस्माकं बुद्धौ आगच्छति. इदानीं वयम् उत्तरं न शृणुमः, श्वः पुनः सन्देहः आगच्छति. अतः अन्यस्य सन्देहः अपि मम ज्ञानं वर्धयति इति दृष्टिः भवेत्. प्रश्नम् आरब्धवन्तः, मम प्रश्नः समापनीयः इति न भवतु कृपया. इदानीम् अग्रिमं समाहारः कुत्र, इतरेतर कुत्र इति पश्यामः. अस्तु మహోదయ, భానం అంటే ఏంటి మహోదయ? ఇక్కడ సమూహ రూపేణే భానం తత్ర సమాహార ద్వంద్వః ఇది డెఫినేషన్. కనపడడము ఒకే రూపంలో కనపడ- చూడాలి, ఆహా, గ్రహించడం. ధన్యవాదాలు. अस्तु अत्र समाहारद्वन्द्वस्य उदाहरणानि वदन्ति. प्राण्यङ्गानां, वयं प्राणिनः स्मः, अस्माकम् अङ्गानां यदा समासं द्वन्द्वसमासं कुर्मः तत्र अवश्यं समाहारद्वन्द्वः करणीयः, इतरेतरद्वन्द्वः न करणीयः. तूर्यङ्गानि, तूर्यङ्गानि इत्युक्ते तूर्यं नाम सङ्गीतवाद्यानि, वीणा, वेणुः, किं वदामः, मृदङ्गं, पणवः, एतानि सर्वाणि कानि सन्ति? वाद्यानि सन्ति. तानि तूर्याङ्गानि इति वयं वदामः. एतेषां समासः यदा भवति तदानीमपि समाहारद्वन्द्वः करणीयः, इतरेतरद्वन्द्वः न करणीयः. सेनाङ्गानि, सेना, युद्धसेना भवति, सेनायाः यानि अङ्गानि, यथा रथिकाः, अश्वारोहाः, गजारोढिनः, एवं सेनायाः विभिन्न अङ्गानि सन्ति. तेषां समासे अपि समाहारद्वन्द्वः करणीयः. उदाहरणं पश्यन्तु, पाणी च पादौ च, पाणिपादं, पाणिपादाः इति कदापि न भवति. मार्दङ्गिकाः, मृदङ्गं ये वादयन्ति ते मार्दङ्गिकाः. पणवं एव वादन्ति, पणवम् అంటే పెద్ద డ్రమ్. पाणविकाः, पणवं ये वादन्ति ते पाणविकाः. एतेषां समाहारः, मार्दङ्गिकाः बहवः सन्ति, पणवं वादयन्ति बहवः सन्ति इति कृत्वा बहुवचने प्रयोगः न शक्यते. मार्दङ्गिकपाणविकम् इति प्रयोगः करणीयः. सेनाङ्गानि सन्ति, रथिकाः, अश्वारोहाः, एतेषां समाहारः रथिकाश्वारोहम् इति एकवचने एव प्रयोगः. इति प्रथमं केटगरी. प्राण्यङ्गानि, तूर्याङ्गानि, सेनाङ्गानि, एतेषां समाहारद्वन्द्वः भवति. द्वितीयः नियमः, येषां विरोधः शाश्वतिकः अस्ति, परस्परविरोधं जन्मना भवति, बहुकालतः अस्ति, शाश्वतविरोधिनः केचन सन्ति. यथा अहिः, अहिः इत्युक्ते सर्पः, नकुलः, मुङ्गीसा, अनयोः समाहारः अहिनकुलम् इत्येव प्रयोक्तव्यं. बहुवचने एतस्य प्रयोगः, द्विवचने वा एतस्य प्रयोगः न भवति. कारणम् एतेषां सर्पनकुलानां सर्पनकुलस्य, क्षम्यतां, सर्पनकुलस्य विरोधः शाश्वतिकः अस्ति. अतः सर्पनकुलम्, अहिनकुलम् इत्येव प्रयोगः करणीयः. सर्पनकुलानामिति ममैव दोषः अस्ति, तादृशप्रयोगः न भवति. द्वन्द्वसमासः अत्र समाहारद्वन्द्वः एव. एवमेव गौश्च व्याघ्रश्च, व्याघ्रः गौ खादति, गां खादति, अतः अत्रापि विरोधः, शाश्वतविरोधः अस्ति. गोव्याघ्रं, काकश्च उलूकश्च, काकः अस्ति, उलूकः अस्ति, अनयोः अपि विरोधः, परस्परं कलहं कुरुतः. उलूकः रात्रौ अटति, काकः प्रातः अटति. अनयोः यदा
एकवारं मेलनं भवति तेषामपि कलहः इति काव्येषु पुराणेषु वयं श्रुतवन्तः। अतः अत्रापि काकोलूकम् इत्येव वक्तव्यं। द्वौ स्तः इति कारणेन द्विवचने वा बहुवचने वा प्रयोगः न करणीयः। समाहारद्वन्द्वे बहूनां पदानां समासेपि समस्तपदम् एकवचनान्तं नपुंसकलिङ्गञ्च भवति। अत्र उपरि अहोरात्रः इति शब्दः अस्ति। वस्तुतः मम सन्देहः आगतः आसीत्, अहोरात्रम् इत्येव शुद्धम्, अहोरात्रः इति मास्तु, अहोरात्रम् इति किञ्चित् परिष्कुर्वन्तु। नपुंसकलिङ्गे एकवचने च भवति समाहारद्वन्द्वसमस्तपदम्। अत्र कोऽपि प्रश्नः अस्ति कस्यापि? भवतु, समीचीनम्। एतावता वयं चतुर्दशपाठे द्वन्द्वसमासस्य परिचयं प्राप्तवन्तः। इतः अभ्यासः अस्ति। यद्यपि अन्येषां केषाञ्चित् पदानां समाहारद्वन्द्वसमासः नित्यः, तथापि अप्रसिद्धत्वात् तत्समासस्य विवरणम् अत्र न कृतं। भवन्तः समासपुस्तके इतोपि लघु लघु समासः नाम द्वित्राणि उदाहरणानि भवन्ति, तदपि भवन्तः द्रष्टुं शक्नुवन्ति। इदानीम् एतेषाम् अभ्यासं कृत्वा वयम् अग्रिमगुरुवासरकक्ष्यायां मिलामः। कियत्पर्यन्तं कुर्मः वयं? अव्ययीभावसमासः न भवत् खलु अस्माकं? न महोदय, न अभवत् महोदय। अव्ययीभावसमासः अत्र कथं दत्तम्? अत्र अव्ययीभावसमासः अस्ति 144 मध्ये, 5 मध्ये। अतः 144 अभ्यासं कृत्वा आगच्छामः। एकं पुटं 340 वयं पठितवन्तः। 440 अभ्यासं कुर्मः। अव्ययीभावसमासमारभ्य अग्रिमगुरुवासरकक्षायां वयं पठित्वा अग्रिमपाठं वयम् अग्रे नयामः। अस्तु, इदानीं शान्तिमन्त्रेण अत्र कक्षाम् अद्यतनकक्षां वयं समापयामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति। एकक्षणम् एका सूचना अस्ति। अद्य आरभ्य 7 दिनानि संस्कृतसप्ताह कार्यक्रमः सम्पूर्णे भारते विश्वे च वयं कुर्मः। श्रावणपूर्णिमा संस्कृतदिनोत्सवः, एवं ततः पूर्वदिनत्रयं नाम अद्य श्वः परश्वः 6 7 8 क्षम्यतां श्वः आरभ्य 6 7 8 10 11 12 6 आरभ्य 12 दिनाङ्कपर्यन्तं संस्कृतसप्ताहः। किञ्चित् संस्कृतसप्ताहसन्दर्भे वयं किञ्चित् संस्कृतप्रचारकार्यं किमपि कर्तुं शक्नुमः। भवन्तः स्वयं स्वस्वस्थानेषु कुत्रचित् विद्यालयं गत्वा वक्तुं शक्नुवन्ति, अथवा अस्माकं भवने एव 10 जनान् आहूय संस्कृतविषये किञ्चित् वक्तुं शक्नुमः। तादृशकार्याणि भवन्तः चिन्तयितुं शक्नुवन्ति स्वयं। तादृशं किञ्चित् विचिन्त्य परश्वः कक्षायां वयं मिलामः। सोममङ्गलवासरयोः अथवा शनिरविवासरयोः अपि कार्यक्रमः भवितुम् अर्हति। तस्मिन् विषये चिन्तयित्वा आगच्छामः। किं प्रत्येकं जनः किमपि कार्यं कुर्यात्, तेन संस्कृतस्य प्रचारः भवति इति अस्माकम् आशा। धन्यवादः सर्वेभ्यः। दिनाङ्के अस्माकं एकस्य अनन्तरं एकः सर्वे वदन्ति अहम् अवगतवान्। गिरिजा महोदय वदतु। గురుగారు నమస్తే. నాకు ఇందాక ఆ సందేహం అర్థం కాలేదు గురుగారు. ఘటశ్చ పటశ్చ ఏతేషాం సమాహారః అనేది, అది ఏకవచనం ఓకే, బహువచనంలో వస్తే కూడా అది ఏకవచనం. బహువచనాలైనా సమాసం తర్వాత ఏకవచనంలోనే ప్రయోగించాలి. సమాహార ద్వంద్వంలో ఏ పదాలకి చేసినా పాణి ద్వివచనం, పాదౌ ద్వివచనం, కానీ సమాసం తర్వాత పాణిపాదం నపుంసకలింగం. అలాగే ఘటః పటః ఘటపటం అయినట్లుగా ఘటాః పటాః అయినా కూడా ఘటపటం అనే అవుతుంది. విగ్రహవాక్యంలో బహువచనం ఉన్న సమాసానంతరం సమస్త పదం ఇతర సమాహార ద్వంద్వం సర్వదా నపుంసకలింగ ఏకవచనే ఏవ భవతి ఇది తాత్పర్యం.
अस्तु महोदय धन्यवादः स्वागतं। धन्यवादः इदानीम् अग्रे మహోదయ నమస్తే మహోదయ. అంటే ఇది అంటే కోవిదాలో వచ్చింది ఒకటి అక్కడ ఇవ్వలేదు సమాసం ఏంటో. సంతాన కామాయ అంటే సంతానం కామయతే ఇది అని రాస్తున్నాం కదా, అప్పుడు ఉపపద సమాసమే అవుతుందండి. సత్యం సత్యం. ఇంకొకటి ఏంటంటే సుజన అంటే శోభన జన అంటున్నాం కదా, అది కొంతమంది కుసమాసము కొంతమంది ప్రాది సమాసం అంటున్నారు, అది కూడా ఇవ్వలేదు. తస్మిన్ విషయం అగ్రిమకక్షాయాం వదిష్యామి సర్వం, चिन्ता मास्तु। సరే, ధన్యవాదాలు महोदय। महोदय नमस्कारः। अहं महोदय 12-दिनाङ्के अस्माकं ग्रामे अहं संस्कृतभाषादिनोत्सवं कारयिष्यामि महोदय। अतः अहं कक्षायां प्रति आगन्तुं न शक्नोमि, कृपया मां क्षम्यतां महोदय। 12 दिनाङ्के खलु? मङ्गलवासरे महोदय। अहं 21-दिनपर्यन्तं सम्भाषणवर्गः प्रचलितवती खलु महोदय, अतः सर्वान् विद्यार्थीन् छात्रान् अहम् आहूय तत् कार्यं करिष्यामि इति सङ्कल्पं कृतवती महोदय। धन्यवादः। अस्माकं ग्रामे का ज्येष्ठाः सन्ति तान् अपि अहम् आहूय एतत् कार्यं करिष्यामि इति मम मनसि सङ्कल्पम् अभवत् महोदय। अतः कृपया न आगन्तुम् अहं शक्नोमि, कृपया महोदय बुधवासरे कक्षा भविष्यति चेत् सम्यक् इति मम अभिप्रायः। धन्यवादः नमस्कारः महोदय। अन्यः कोऽपि? धन्यवादः महोदय। अस्तु, धन्यवादः महोदय। पठम् इत्युक्ते वस्त्रं वा महोदय? आं सत्यं।